अथ सप्तत्रिंशोऽध्यायः। कर्कराशेः आश्लेषनक्षत्रस्य द्वितीयचरणम्। शिव उवाच अलर्कस्य पुरे देवी शूद्र एको वसत्पुरा शूद्राचाररतो नित्यं विक्रयं कुरुते सदा गोमहिष्यादिव्यापार व्ययं कुर्या दिने दिने गोधनानि बहून्येव तेषां रक्षा न जायते दुर्लभ इति विख्यातो महाज्ञानी सदा वसत् एकदा तस्य गोवृन्दे वने तिष्ठति भोनगे महावृष्टिस्तत्र जाता गावश्च पीडिता भृशम् तासां मध्ये बह्व्यो गावो वर्षणेन मृताः पुरा रक्षां शूद्रो न कुरुते तृणैराच्छादनादिभिः एवं बहुगते काले शूद्रस्य मरणं तदा नरके पातयामास यमदूतो यमाज्ञया बहुवर्षसहस्राणि भुक्त्वा नरकजं फलम् नरकान् निर्गतो देवी गजयोनिमवाप्तवान् गजयोनिं ततो भुक्त्वा मानुषश्चाभवत् ततः स्वकर्मणः परित्यागं यतः कृत्वा वरानने ततः कर्मफला देवी नैवः पुत्रः प्रजायते गोसहस्रतु यत्पूर्वं मृतं वृष्टिजलेन वै तेन पापेन भो देवी तस्य व्याधिरभून्महान् कृतं दानं पुरा देवी सर्वपर्वणि चाञ्जसा तेन पुण्येन भो देवी धनधान्यगजाधिकम् तस्य शान्तिं प्रवक्ष्यामि शृणु देवी सुशोभने ब्राह्मणाय दशांशं च दानं दद्यात् सुरप्रिये गायत्री लक्षजाप्येन जपं कुर्यात् प्रसन्नधीः दशांशं हवनं देवी मार्जनं तर्पणं तथा दशवर्णास्ततो दद्यात् ब्राह्मणाय वरानने एवं कृतेन सन्देहो वरः पुत्रः प्रजायते रोगाः सर्वे क्षयं यान्ति नात्र कार्या विचारणा इति 37ोऽध्यायः।